भगवद्गीता पदिनञ्जाम् अध्ययम् ॐ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलमदस्यागम् अश्वत्तं ब्राहुरव्ययं चन्दांसि यस्य पर्णानि यस्तं वेदस सवेदविद अधश्चोक्तं प्रहृशासस्य शागा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलां यनुसन्धदानि कर्मानुबन्धिनि मनुष्यलोके न रूपमस्येहतदो बलत्यते नान्दो न ना चादिर्न सम्प्रदिष्टा अश्वत्थमेनं सुविरूढमूलम् असङ्गशास्त्रेण पृथेन चित्वा तदपदं तत्परिमाविदव्यं यस्मिन् गदादमे निवर्तन्ति भूय त्वमेव चाद्यं पुरुषप्रवृद्धे यद् प्रवृत्ते प्रसिद्धा पुराणि निर्माणमोहाजिदसन्ददोषा अध्यात्मनित्या विनिवृत्तकामा गन्द्वैविमुक्तासुगदुक्तसंज्ञैर्गच्छन्त्यमूढापदमव्ययं तदभासयदे सूर्यो न शशाङ्गो न पावगः यत्त्वन्त्वाननिवर्तन्ते तत्त्वामपरमं ममा मम मा। वांश्यो जीवलोके जीवबूदः सनादनः मनश्श्राणीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापृत्यमतीश्वरः हृदिदज्ञानि संज्ञानि वायोर्गन्ध्वानि वाशयातर् श्रोत्रं चक्षुस्पर्शनं च रसनं प्राणमेव ज मनश्चायं विषयानुपसेवते उक्रामन्दं स्मितं वापि भुञ्जानं वा गुणानिकं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्धो योगिनश्च्यम् पश्यन्द्यात्मन्यवस्थित यदंदो प्रतदात्मानो न्यायं पश्यन्द्य चेदस यदा प्रत्यक्षतम देजो जगत बासा यदे किलम यच्चंद्रमस्ति यच्चाद्नाव तत्ते जो, जो विद्धि पुष्णामि चौषधी सर्व सोमो भूत्वा रसात्मगः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणाप्राणसमायुक्तं पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्धिविष्ट मत्तस्मृते च वेदैः स सर्वैरहमेव वेद्यो वेदान्तकृत्वे दविवे द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि उच्यते उत्तम पुषस्व परमाग्रे दुदाह यो लोकमा विश्व प्रदत्व्यय ईश्वर यस्मा अक्षरा चोत्तम अदोस्मित दें दे यो मामेवमसम्मूढो जानादिपुरुषोत्तमं स स भवेद्भजदि मां सर्वभावेन भारद इद शास्त्रम् इदमुक्तं भयानग एद बुद्ध्वा बुद्धिमान् स्यात् हृदकृत्यस्य भारद स्त इति श्रीमद्भगवद्गीतास्तु उपनिषस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः